Namaste devotees. Maryada Purushottam Lord Ram will be pleased by remembering Lord Hanuman, and Lord Hanuman will be pleased by remembering Lord Ram. Today in this video we are chanting Ramanjaneya Mantra. Anjaneya is another name of Lord Hanuman. By listening to this mantra, sins will be destroyed, negative energies will be destroyed, accidents will be prevented, and peace of mind will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. प्राणपहर्त्रे दैत्यानां रामप्राणात्मने नमः। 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 प्राणपहर्त्रे दैत्यानां रामप्राणात्मने नमः।